वामदेव ओम भद्र परमेक्षमीर्यजत्रा स्थिरं रंगे सुष्ठिता सहस्न बुद्धि वेशम देवहितं यदायु ओम स्वस्ति न इंद्रो वृत्तश्रवा स्वस्ति न पूषो विश्ववेदा स्वस्ति नस्तष्टो अरिष्टनेमि स्वस्ति न ब्रह्म भूयोर्दधातु ओम गणपते ओम शांति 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 त्वमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं दत्तासि तमेव केवलं हन्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात्मदायिसि नित्यं पुरुषं वच्मि सत्यं वच्मि अब्रह्म अवक्तारम् अश्रोतारम् अदातारम् अवधातारम् अवानुशेषिषति अवधूतात् अवपुरुषात् अवदरस्तात् अवदक्षिणात् अवचरात् अवोग्रात् सर्वतो पाहि पाहि समन्तात् त्वं वाङ्मय च चिन्मयं त्वं वाङ्मय च ब्रह्ममयं त्वं वाङ्मय च द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं प्रयोजयति सर्वं जगदिदं तद्वसिष्ठति सर्वं जगदिदं परिलयं नेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभाय त्वं चत्वारि वक्तानि त्वं गुणत्रयातीतं त्वं स्थानत्रयातीतं त्वं देहत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारसि नित्यं त्वं शक्तित्रयात्मकं त्वयोगिनो ध्यायन्ति नित्यं त्वं शक्तित्रयात्मकं त्वयोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्रं विष्णुस्त्रं रुद्रस्त्रं इंद्रमस्त्रं अग्निस्त्रं वायुस्त्रं ब्रह्मस्त्रं सूर्यस्त्रं चंद्रमास्त्रं ब्रह्म भूयों सर्वं गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरं अनुस्वारपरतरम् अर्धेनुरुसीतनं तारेणुरुतम् एकतत्त्वं अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारपश्यन्तिरूपं बिन्दुरूपं नादं सन्धानं सहितचर्चा गणेशविद्या गणकुरुषी नेतृदायिनि छन्दं गणपति देवता ओम गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरस्रं पार्श्वं कुशधारिणं रक्तचन्दनं वरदहस्ते वीर्वानुभूषकध्वजं रक्तलम्बोदरं शुक्लवर्णं रक्तवाससं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पैस्तुजतनं भक्तानुकम्पितं देवं जगत्कारकं उच्यतं अविर्भूतो सृष्टितो प्रकृते पुरुषोत्तमदेव ध्यायतो नित्यं स योगी योगिना परमो राष्ट्रपते नमो गणपते नमो प्रथमपते नमस्ते लंबोदरे एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदभूते नमो नमः एतमतर्वशिष्य योगितोऽथ ब्रह्म भूयां कल्पते स सर्वं विघ्नवान्दते स सर्वं सुखविवेदते सायं धियानो दिवसभूतं पापं नाशयति प्रातः धियानो रात्रिभूतं पापं नाशयति प्रायः सायं प्रातः प्रयुजनो पापो भवति सर्वं धिया पविघ्नो भवति धर्मार्थ काम मोक्षं विन्दति इदमतर्वशिष्यं शिष्याय योग्यहि देवोदायस्य पापिज्ञानं भवति सहजवर्तनान् च कामयति यत्तेन साधति तेन गन्तव्ये चिन्तति वाङ्मयान् भवति चतुर्भ्यां अनुष्ठानं च बुद्धिः विद्यावान् भवति इदमतर्ववाक्य ब्रह्मा विद्यां वेदेत वेति कदाचिदिदं यो गुरुवाक् वेजयति स वैष्णवो भवति यो राज्यं जयति स यशोवान् भवति मेधावान् भवति यो मोदकसहस्रवर्णयति स वाञ्छितफलं प्राप्तो नीयस्थान् साज्य समीर्य भीचते स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणा साम्य ग्रहिस्थ सूर्य वर्चस्वी भवति सूर्य गृहे महानद्या प्रतिभा सान्निध्यो वाचपत्वा सिद्ध मंत्रोनि भवति महाविघ्ने प्रमुच्यते महादोषा प्रमुच्यते महापापा प्रमुच्यते स सर्वं विभति एवेदम् इतु निषदनम्।